अक्षस्र कुंभ चिंता लिखित वरकराम प्रेक्षणाम मुग्ध संस्थाम अच्छा कल्पाम अतुच्च स्थान जगन भराम भारती ताम नमामि। वाचनव्यक्तां वकुन्देन्दुरुचिषां धर्मबालां पुत्राणां पठ्यतां तृतीयखण्डः। अद्य तृतीयखण्डस्य अन्तिमः जी विवेकस्तृतीयः अस्य अध्वा अध्वा इत्यस्य अध्वा भवेत् अध्वा भवेत् चेत् अपकर्षवशात् इत्यस्य अस्य ऋषिचरणैः व्याख्या कृता पूर्णतया। तदवच्छूर्तिरतो दशेयं पक्षद्वये स्फुरदपूर्तियोगाः पूर्ति अभिपूर्तियोगाः पक्षद्वये स्फुरेत् स्वप्नस्य मिश्रत्वता प्रतिपादनाय स्वप्नस्य मिश्रत्वा इति स्पष्टं हाँ मिश्रत्वं तो जी शुद्धत्वं भवति शुद्धत्वं मिश्रात्वं भवति कंचुकं जी जी और इति अध्वं नाम अध्वा खडद्वेषु षडध्वनां अष्टत्रिंशत्तत्त्वान्तर्वर्तित्वं सकलाः मित्रात्वम् अशुद्धात्वं शुद्धात्वं मिश्रात्वं और विद्यातः उपरि अर्थात मंत्र प्रलयाकल विज्ञानाकल प्रलयाकल विज्ञानाकल मंत्र महेश्वर मंत्र महेश्वर शिवः शक्तिः शिवः एतेषां शुद्धत्वा इति नाम भवति। दिवाकर जी माइक मैं आपका बंद कर रहा हूँ, थोड़ा सा डिस्टर्बेंस आ रहा है। अच्छा मेरे माइक से हाँ ठीक है कोई करो। अथवा भवेचिदपकर्षवशाद् अशुद्धः। अच्छा दिवाकर जी ऑन करिए जी। अथवा भवेचिदपकर्षवशाद् अशुद्धः शुद्धस्तनौ भवति चैत्यपदापकर्षात्। शुद्धस्तनौ भवति चैत्यपदापकर्षात् चैत्ययोरुपचयापचयावशेषान् चिच्चैत्ययोरुपचयापचयाविशेषान् मिश्रो हि मायिकपदं भवतीदमध्वा। मिश्रो हि मायिकपदं भवतीदमध्वा। इदानीम् अध्वनां शुद्धाशुद्धिः मिश्रत्वम् इति कथं निर्णेयम् इति 20तमे सूत्रे वर्ण्यते। चिदपकर्षात् अशुद्धः भवति। यदानीं चित् चैत्येन अभिभूयते चैत्येन आक्रान्तः स्यात् तदानीम् अशुद्धात् जी शुद्धस्तनौ भवति। यः विचारितमस्ति चैत्यपदापकर्षात्
चैत्यपदापकर्षात् शुद्धात्वा भवति। जी। अशुद्धात्वा अशुद्धाद्वा तो चित् शुद्धत्वं भवति चिदपकर्षवशात् चिदपकर्षवशात् शुद्धः भवति। तदानीं शुद्धस्तनौ नाम शुद्ध शरीरं शुद्ध कलेवरः शुद्धं भवति। चित् चैत्ययोरुपचयापचया विशेषान् अविशेषतः यदानीं कदाचित् चित् इत्यस्य उत्कर्षः कदानीं चैत्य इत्यस्य उत्कर्षः एवं यदानीं तद्नियमः न भवति तदानीं मिश्रार्थः भवति। जी जी शुद्ध शुद्ध मिश्रार्थानाम् अस्मिन् शास्त्रे ये अस्य अन्यत्र विमर्शात् प्रकार प्रसंगः अत्र नास्ति, किन्तु अस्मिन् शास्त्रे अस्मिन् नाम मातृका विवेक प्रकरणे अध्वनां शुद्धाशुद्धिः एवं निर्णीयते। अर्थात् चित् चैत्योः उत्कर्षापकर्ष तारतम्येन उभयोश्च उत्कर्षापकर्ष विशेषाभावात् त्रिधा भवति अद्वैतिः। अद्वैति चिदपकर्षवशात् चैत्यस्या चित्तत्वस्य अपकर्षे व्याप्यत्वे प्राप्ते तद्वशात् अशुद्धः अर्थः भवति। अग्रे पठ्यते। तत्र अशुद्धाद्वा भवति यत्र यतः व्याप्यत्वात् अपकर्षः तदेव पदम् अशुद्धाद्वा इति व्यवह्रियते। भेद जाग्रत् जड सुषुप्तिश्च शुद्धाद्वा इत्यर्थः। तत्र चैत्यव्याप्तेः एकाधिपत्येन चितः व्याप्यत्वात् असौ अध्वा चैत्यपदापकर्षात् शुद्धो भवति शुद्ध इति व्यवह्रियते। तुर्यपदं शुद्धाध्वा चिद्व्याप्तिः एकाधिपत्येन चैत्यस्य व्याप्यत्वात् इदं मायिकपदं स्वप्नपदं चित् चैत्ययोः उपचयापचया विशेषात्। उपचयः व्यापकत्वम् अपचयः व्याप्यत्वम् तयोः अविशेषः सामान्यभावः। चित् चैत्ययोः चित् चैत्ययोः सरलम् एतत् मिश्रात् इति व्यवह्रियते। विश्वस्य यत् पारमार्थ्यात् तद्व्याप्तिप्रतीतिरेव शुद्धिः। तद्वान् शुद्धः चैत्यव्याप्तिः कदाचित् षडत्वविधौ शुद्धिः प्रसङ्गः यापि मा भूत् इति तद्व्यावर्धनाय अत्र विषयनष्टि विश्वस्य चिन्मयत्व परमार्थत्वात् तद्व्याप्तिप्रतीतिरेव शुद्धिः। यतोहि परमार्थतः विश्वं चिन्मयम् एव। तदस्माभिः शिवदृष्टिशास्त्रे अधीतं। शिवदृष्टिशास्त्रे अस्माभिरधीतं यद् विश्वस्य परमार्थतः चैतन्यात्मकमेव। तेन तत्र चिता चैत्येन तस्य अपकर्षः न सम्भवति। तस्य व्याप्तेन अनुसन्धानम् एव शुद्धिः। एवं विधात्र शुद्धि अशुद्धि मिश्रत्वं निर्णेतव्यं, न तु शास्त्रान्तरे यथा भवन्ति। शास्त्रान्तरे तु अध्वशुद्धिर्भवति यथा चिदघटिकायां तद्दाहकं भवति आप्लावनं सफलीकरणम् एवं कृत्वा एवं विधा तान्त्रिक भावनया क्रियया अध्वशुद्धिर्भवति। तादृशी शुद्धिः यः अत्र नाभिप्रेयते। अत्र केवलं चैतस्य परमार्थिकत्वं तेनैव चित् चैत्यस्य व्याप्तिः अनुसन्धानं तावत् शुद्धिः। स्वप्नस्य अशुद्धार्थप्रवचन प्रस्थाने सर्वस्याप्यर्थनः स्वरूपं व्युत्पादयति। अचयि इति जातम्। आत्मा वकार वपुषाणुरुकार एव
आत्मा आत्मा वकार वपुषा वकारवपुषा नरुकार एव। नकार एव। देहात्मनैव खलु संसृतिरश्च जन्तोः देहात्मनैव देहात्मनैव खलु खलु संसृतिरस्य संसृतिरस्य जन्तोः। जन्तुः। देहं च तात्विकममुष्य सुषुप्तमेव देहं देहं च च तात्विकममुष्य तात्विकममुष्य सुषुप्तमेव। सुषुप्तमेव। स्वप्ने तदत्र मन एव शरीरताभाक् स्वप्ने तदत्र तदत्र मन मन एव एव शरीरता भात्। शरीरताभाक्। आत्मा वकारवपुषाणुरुकार एव अणुः वकार यरलव इति सुषुप्ति अवस्था मातृकाणां यरलवानां यरलवेभ्यः सम्बन्धः क्रियते। तो आत्मा वकारवपुषा अणुः उकार एव देहात्मनैव खलु संसृतिरस्य जन्तोः संसृतिः देहात्मना एव। देहात्मभावपूर्वं सर्वे जनाः संसरणदशायाम् अहं देहः इति भावम् अधिकृत्य जन्तोः संसरणं भवति। देहं च तात्विकं मुष्य सुषुप्ते देहः जडत्वात् सुषुप्तं स्वप्ने तदत्र मन एव शरीरताभाक्। पुरा प्रोक्तं यत् शरीरे मनः वस्तुतः मन एव शरीराकारतां प्राप्नोति। जी प्रकरणम् उपसंहरन् स्वप्ने मनस एव शरीरत्वम् इति विपत्तिविषयात् विषयत्वात् सविशेषं प्रतिपादयति। आत्मा वकार तस्य टीका पठ्यते। जी आत्मेति अकारादिरूपे सुषुप्तिपदे आत्मस्थानीये यः उकारः स्वयं उकाररूपः एव आत्मा स्वप्नपदे वकारवपुषा वकाररूपेण अणुः संकुचितः। अस्य वकाररूपस्य जन्तोः कश्चित् अत्र रामसराई जी नागतः इति सूत्रं वर्तते। उकारः इति उभयोः अपि संगतिः सुश्रुतैः वर्तते। वकारवपुषा अणुरुकार एव वकाररूपेण साधारणतया उकार एव प्रणवार्थे उकारः स्वप्नावस्थायाः स्वप्नावस्था वाचकं भवति। जी किन्तु स एव आत्मा पदे वकाररूपेण यरल इति अग्रे यकारः भवति जी आत्मा स्वप्नपदे वकारवपुषा वकार एव। वकार एव कुत्र जातम् इदानीं वकारवपुषा वकाररूपेण अणुः संकुचितः। वकाररूपस्य जन्तोः जीवस्य देहात्मना एव देहरूपेण एव संसृतिः संसरणं खलु शिववत् देहबन्धं विना निर्मल चिदाकाशरूपेण संसरण लीलाचमत्कारानुसन्धानं न संभवति इति भावः। अतः जीवस्य संसरणे देहमवश्यं स्वप्ने मनः कल्पितम्। शिववत् देहबन्धनं शास्त्रान् वर्तते यत् यथा जनाः आत्मनः अहं देहः इति सर्वेषां दृढः प्रत्ययः भवति तद्वत् यदि अहं शिवः इत्यपि दृढः प्रत्ययः स्यात् यद्वा अहं ब्रह्म दृढः प्रत्ययः स्यात् स तु तदानीमेव जीवन्मुक्तः भविष्यति। तदानीमेव स जीवन्मुक्तः। इत्येव अभिप्रयन्नत्र उच्यते। शिववत् देहबन्धनं विना निर्मलचिदाकाशरूपेण संसारलीलाचमत्कारानुसम्भवति भावः। एवं न सम्भवति इति संसरणे देहमवश्यं स्वप्ने मनः कल्पितं। तात्विकं देहं सुषुप्तमेव निमीलितबहिरिन्द्रियग्रामं
सच्छय्यातलं न जहाति निमीलित बहिरिन्द्रियग्रामं सत् शय्यातलं न जहाति इति भावः। तस्यैव स्वप्नसंसारिणः तस्यैव स्वप्नसंसारिणः जी जी संसारिणत्वे तस्यैव स्वप्नसंसारिणः अधिष्ठातृत्वे स्वप्नसंभावित अंगुलिच्छेदादेः जागृति संपात प्रसक्तेः। यद्यपि तात्विकस्यापि देहस्य मनोमूलत्वं तथापि लौकिकप्रतीत्यपेक्षया अतात्विकं मनःकृतमिति उक्तम्। तस्मात् कारणात् अत्र स्वप्ने मन एव पारिशेष्यात् इति भावः। शरीरताभात् शरीरत्वं भजति इति संप्रतिपन्नं लौकिकस्यापि इत्यर्थः। स्पष्टं जी जी। ये अंगुली छेदन स्वप्न संभावित अंगुली छेदा जागृति संपाद प्रसक्ते न भवति जी। जागृति न भवति। जागृति न प्रसज्यते। स्वप्ने अंगुली संभावित अंगुली छेदा संपाद प्रसक्ते कथं स्वप्न संसारिणो अधिष्ठातृत्वे इति आपत्तिः देहं सुषुप्तम् इति आपत्तिः क्रियते। सच्छय्यातलं न जहाति इति भावः। तस्यैव शय्यातलं स्थितस्य देहस्य स्वप्नसंसारिणो अधिष्ठातृत्वे स्वप्नसंभावित अंगुलिच्छेदादेः जागृति संपात प्रसक्ते यतो हि न भवति एव विपरीतं। यतो हि स्वप्नावस्थायां यदि अंगुलिच्छेदः स्यात् जागृतावस्थायाम् अंगुलिः यथावत् लभ्यते। यद्यपि तात्विकस्यापि देहस्य मनोमूलत्वं तथापि लोकप्रतीत्यपेक्षया अतात्विकं मनः कृतम् इत्युक्तम्। तात्विकस्य देहस्य मनोमूलत्वं तथापि लौकिकप्रतीत्यपेक्षया लोकरूढ्या यथा प्रतीतिर्भवति अतात्विकं मनः अतात्विकं देहम् इति मनः कृतम् इति उक्तम्। तस्मात् कारणात् तत् स्वप्ने मन एव परिशेष्यात् इति भावः। शरीरताभाक् शरीरत्वं संप्रतिपन्नं लौकिकस्यापि अर्थः। स्पष्टं भवति। इदानीं अस्य संक्षेपः आरभ्यते। तृतीयखण्डस्य सारांशः शम्भोर्दक्षिणमक्षिभूतवितते शोषे नेत्रं मध्यममुष्यलोकदक्षरम्। इदानीं यरलवां स्वप्नावस्था संबन्धः कथं भवति संक्षिप्य अस्मिन् सर्वान्ते येषु श्लोकेषु दीयते। श्लोकानि शिवानन्दनाथेन निर्मितानि। वृत्तिकारे नेत्रं मध्यममुष्यलोकदहने जागर्तिरेवाक्षरम् विश्वाप्लावककर्मठं पशुपतेर्वागेक्षणे वाक्षरं त्रैनेत्रं पदमादधाति जपतामेतत्त्रयीनां। विदानीम् उपासना सौकर्या शम्भोः दक्षिणमक्षीभूतवितते अर्थात् शिवस्य दक्षिणाक्षी दक्षिणे नेत्रे नकारः भवति। जी मध्ये रेफं जागर्ति नकारः वामनेत्रे वामे नेत्रे विश्वाप्लवक कर्मठं पशुपतेर्वामे क्षणे वाक्षरम्
ये संगति अपि वर्तते। विततेः भूतविततेः शोषे एकः शोषणं भवति, हाँ जी तदनन्तरं जी दाहनं भवति, हाँ तदनन्तरम् आप्लावनं भवति, जी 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 तदनन्तरं भवति जी जी सकलीकरणं। जी सम्यक् सम्यक् यदा सम्यक् अथवा हाँ भूतशोधनेपि एवं हम्म क्रिया वर्तते। दक्षिणे यक्षिणे भवति यकारः, यकारेण शोषणं भवति प्रपञ्चस्य। हम्म मध्यनेत्रे भवति रकारः, रकारेण दहनं भवति। जी शोषणं, दहनम्, दहनम् आप्लावनम्। जी आप्लावनं यकारेण, दक्षिणेत्रेण दहनं, मध्यनेत्रेण आप्लावनं, रकारेण दक्षिण कारेण दक्षिणेन शोषणं मध्यमेन दहनं वामेन आप्लावनम् विश्वाप्लावनकरमठं पशुपते वामेक्षणे वामेक्षणं वा क्षरं वा वकाराक्षरं वकाराक्षरम् या र वकाराक्षरः। त्रैनेत्रं पदमा दधाति जपताम् एतत्त्रयं देहिनम्। लकारः क्व गतः? कुत्र लकारः लकारः लकारस्तु न गतः यकारः रकारः वकार लकारः वकार वा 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 अक्षरम् लकारः वर्तते। पशुपतेर्वामेक्षणे वाक्षरम्। त्रैनेत्रं पदमा दधाति जपताम् एतत्त्रयं देहिनाम्। यारा वा इति अयवरट् इति स्तोत्रे हाँ अयवरट् जी जी अयवरट् इति अकार यकार रकार वकारः। हम्म, अयवरट् इति लकारः येषु माहेश्वरसूत्रेषु लकारः अग्रिमे सूत्रे यतः जी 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 इन्दिकेश्वर हाँ हाँ पृथिव्याः मुक्त्वात् लकारः पृथक् उल्लिखितं महेश्वरसूत्रेषु। त्रैनेत्रं सुप्त्या मगनस्य जलधौ विश्वस्योद्धृत्यारणात् मन्त्रविद्भिर्यवर्गोऽयं धारणा शक्तिरुच्यते। अत्र शिवशास्त्रेपि पातञ्जलेषु अपि पञ्चतत्त्वानां धारणा इदानीं भवति। भवति यमनियम आसन प्राणायाम, पश्चात् भवति प्राणायामानन्तरं भवति प्रत्याहारः, तदनन्तरं धारणा भवति। पृथ्वी आप्यधारणा, आग्नेयीधारणा, यद्वा वायव्यधारणा एतेषु यारा वा इत्यादि अक्षराणाम् एव वर्णाक्षराणां चिन्तनं भवति। मन्त्रविद्भिर्यवर्गोऽयं धारणाशक्तिरुच्यते। ये मन्त्रविद्भिः येषां यत् योगिभिः प्रत्याहारानन्तरं या धारणा क्रियते, मान्त्रिकैः या रा वा इति अक्षराणां चिन्तनेनैव सा धारणा सिद्धिः एतेषां जायते। मन्त्राणाम् अचिन्त्यवीर्यत्वात्। तत्र किमपि यत्नादिकं न लगति। तर्हि एव तान्त्रिका यथा श्रवणालसानां कृते केचन शास्त्राणि सन्ति, कानिचित् शास्त्राणि सन्ति श्रवणालसानां, तथैव योगानुष्ठाने अलसानां कृते आगमिकी तान्त्रिकी पद्धतिर्भवति। स्थितिरिन्द्रियैः विश्वस्य लकारे मानस्ये यथा तदिन्द्राख्या लकारस्य मन्त्रवित् साम्प्रदायिनी। अर्थात यथा इन्द्रे लकारः इन्द्रस्य अपि बीजाक्षरं भवति। बीजनिघण्टु इत्यादौ लम् इति अक्षरम् इन्द्रस्य वाचकः। स्थितिरिन्द्रियैः विश्वस्य लकारे मनसे तथा तदिन्द्राख्या लकारस्य मन्त्रवित् साम्प्रदायिनी। लकारः विश्वस्य लकाराणि आदौ तत् विश्वस्य वकारेण यकारेण दक्षिणाक्षे भूतविततेः
कस्य विदतिः इति न प्रोक्तम्। शोषणम् अपि प्रोक्तं किन्तु कस्य शोषणम् इति न प्रोक्तम्। प्लावनं प्रोक्तं वकारेण किन्तु कस्य प्लावनम् इति एतावता न प्रोक्तम्। जी तो इदानीं वक्ष्यति रहस्यम् इदानीम् उद्घाट्यते। विश्वस्य लकारे मानसे तथा इन्द्ररूपस्य तदिन्द्राख्यालकारस्य मंत्रवित् सांप्रदायिनी। ये सांप्रदायिकं मंत्रविदां ये रहस्यं वर्तते यत् लकार इन्द्राख्यः लकारः यद्वा लकारः विश्वाकारः लकारः यद्वा पृथ्वी पृथ्वी इत्यादि संपूर्णं यत् निर्दिष्टं सृष्टिजातं लकारेण निर्दिश्यते तो तस्य लकारस्य शोषणं दाहनम् आप्लावनं भवति। अतैव लकारः सर्वान्ते। राम सगाई जी संप्राप्त जी संपद हम प्राप्तवान्। ये ऊयः ऊ इति सूत्रेण जी संपद तत्र कश्चित् काचित् विप्रतिपत्तिः आगता। जी जी अकारादि सुक्ते स्थानीये उकारः स्वयम् उकार एव आत्मा स्वप्नपदे वकार वपुषा वकार रूपेण संकुचितः। अच्छा अच्छा नहीं वकार रूपेण जी संपद स्वयंपद तत् दुधा स्थिति भवति उ इत्यस्थाने उ भवति अनन्तरं प्रगति संज्ञा भवति अन्त इयण् भवति वीति ऐसा उ इति वीति इति प्रयोगः भवति। अतः उ इत्यस्थाने हाँ वा वीति वीति इयणादेशः वि वा इति भवति इति उकारस्थाने वकारः सम्पद्यते। संप्रसारणम् इदमेव खलु? नहीं संप्रसारणं तु भिन्नं। संप्रसारणं जहाँ इयण् स्थाने उकारः भवति। अच्छा इयण् स्थाने विलम्बेन क्षन्तव्यः चतुर्वादनं यावत् पञ्चवादन कक्षा भवति अतः विलम्बः जातः मम क्षन्तव्यः अहं न। अच्छा तो कक्षायाम् इदानीम् अन्तिमः सङ्ग्रहश्लोकानि पञ्चश्लोकानि सन्ति। इदानीम् नाम रिक्ताः इदानीमेव रिक्ताः। तर्हि विस्तारेण भविष्यति। मंत्रभेदविर्वर्गोऽयं यवर्गोऽयं धारणाशक्तिरुच्यते। स्थितिरिन्द्रियैः विश्वस्य लकारे मानसे तथा तदिन्द्राख्यालकारस्य मंत्रवित् सांप्रदायिनी। लकारस्य इन्द्राख्या भवति तो इन्द्रेण इन्द्रः एव विश्वाकारेण स्फुरति तस्यैव इन्द्रस्य शोषणं दाहनम् आप्लावनम् इत्यादिकं भवति। तो अत्र यरलाभः इति स्थाने तेभ्यः माहेश्वर सूत्रानुसारी पद्धतिः अनुसृता स्वतन्त्रानन्दनाथे। बलभित् प्रोक्ता नवता नाम राक्षसः वकारं च लकारं च भित्वा बुद्ध्याति तीक्ष्णया। बलभित् प्रोक्ता न हि तन्नाम राक्षसः। अत्र पाठभेदः अस्ति कोष्टके दीयते यत् बलभित् नाम बलभित् कश्चित् राक्षसः आसीत्। बलभित् इति नामधेयः कश्चित् राक्षसः भवति। बलभित् तु इन्द्र एव खलु स्वामिनः? भगवन् बलभित् इति इन्द्र एव खलु? बलः राक्षसः बलभित् तु इन्द्र एव। तो इन्द्र बलभित् नाम कश्चित् राक्षसः न भवति इति नवता नाम राक्षसः। नवता राक्षसः तो कः अस्य भेदनं कथं क्रियते? वकारं च लकारं च भित्वा बुद्ध्वाति तीक्ष्णया यत् बुद्ध्याति तीक्ष्णया तीक्ष्णबुद्ध्या भवतः स्वकीये वा नेत्रचक्रेषु विश्वं तद्दाहन दाहन शोषण दाहन आप्लावनादिकं लकारस्थानस्य प्रपञ्चस्य यः जानाति स एव बलभित्। बल नाम कश्चित् राक्षसः
बलभित प्रोक्ता नतन्नाम राक्षस। अत्र ये यथा पाण्डुलिप्यादौ त्रुटिताक्षराणि भवन्ति, यद्वा अत्र संभवतया अत्र शीर्षकाक्षर संयोजनतया सन्ति। अन्यत्र टीकायां बलभित प्रोक्तः न तन्नाम राक्षस। तो तीक्ष्ण बुद्ध्या यह वकारं लकारं हित्वा, अर्थात् यस्य शोषणं दाहनम् आप्लावनं भवति लकारस्थानीयस्य, तीक्ष्ण बुद्ध्या अर्थात तस्य भावनादिभिः भ्रूमध्ये यः वकार लकारं हिनत्ति स एव बलवित् अर्थात तस्य ऐन्द्रं, यथा कस्यचित् मंत्रस्य उपासना फलम् ऐन्द्रं सारस्वतं प्राप्य ऐन्द्रं प्राप्नोति, इन्द्रस्य भावं प्राप्नोति। और बलभित् तत्र अर्थांतर ऊहे वकार लकार स्वाधिष्ठान वकार लकारः बादिलान्तं स्वाधिष्ठान चक्रे वम भम वम यम रंग लंग एतेषां वर्णानां, तो एतेषां भेदनं क्रियते तांत्रिकया रीत्या पंचमकारेणैव मपञ्चकं द्वितीयागे विशिष्टया रीत्या स्त्रीप्रसंगे कृते सति एव स्वाधिष्ठानचक्रस्य भेदनं भवति। और ये अगृहस्थपक्षे तत्र त्रिधास्य परिक्रमणं कृत्वा स्वाधिष्ठानचक्रस्य मूलाधारे स्थीयते, मूलाधार मणिपूरके आगम्यते। तो तत्रापि महत् अतितीक्ष्णबुद्ध्या एवं भवितुं शक्नोति। भावनायाः संवेगेनैव स्वाधिष्ठानचक्रस्य भेदः क्रियते। तो वकारं लकारं च भित्त्वा अतितीक्ष्णया भित्त्वा ये बलभित्, तस्य बलभित् इति संज्ञा भवति। और कस्यचित् राक्षसस्य मारणेन इंद्रः बलभित् न भवति। स्पष्टं? जी भेद प्रत्यय घस्मरै प्रत्ययैर्यकारात्मकैः भेद प्रत्यय घस्मरैरनसैः पेयैर्यकारात्मकैर् लाकारैरुपदंशनैश्च रदनोत्पत्तिक्रियायाः फलैः मायां ये समुपासते कुधियः तेषां यवर्गस्थितं माया स्फूर्तिरहस्यमन्तरचिरा उद्योतते स्वात्मनि। भेद प्रत्यय घस्मरैः नवरसैः पेयैः यकारात्मके, यकारेण पुरा यकारेण किं प्रोक्तं? शोषणं जी। तो भेद प्रत्यय नवरसैः शांत अद्भुत करुण वीरहास्य रौद्र विभत्स भयानक श्रृंगारादिभिः नवरसैः नियति सहितैः नवरसैः यकारात्मकैः पेयैः, अर्थात यत् पेयं भवति नाम प्रत्ययघस्म भेद प्रत्ययघस्मे नवरसानाम् अपि षट्चक्रेषु संस्थितिः भवति नवचक्रेषु। एतेषां रसानां घस्मरेण रसान् आत्मसात् करणेन लाकारैः आकारैरुपदंशनैः शरदनुत्पत्तिक्रियायाः फलैः लाकारैः उपदंशन दंशन लकारः रदन इति उच्चारणस्थानमपेक्षया कश्चित् उपक्रमो भविष्यति। अस्य व्याख्यात्रिणा अपि प्रश्नवाचकं प्रश्नसूचकम् अत्र दत्तम्। एवं विधा ये मायाम् उपासते कृतधियः तेषां यवर्गस्थितिः। एतेषां ये तादृशी मायाम् उपासते दर्शने अस्य विस्तरः रामसलाई जी तस्य विस्तरः प्रतिज्ञायाः ईश्वर
ईश्वर प्रत्यभिज्ञा विमर्शिनी टीकायाम् अस्य रसानां दन्तानां दन्तरसः इति पदेन अच्छा अच्छा एतेषां अच्छा जी जी लाकारे उपदंशनैः च दंशनैः दन्तैः रदनोत्पत्तिः रदनानां दशनानां उत्पत्तिक्रियायाः फलैः ये सर्वे सर्वं फलैः ये नवरसैः यकारात्मकैः तत्सर्वम् एभ्यः निरप्रत्ययः स्मरः जी एतावता लकारः सूचितम् लकारः ये समुपासते एवं विधां माया ये उपासते कृतधियः विद्वांसः यद्वा लब्ध शक्तिपातादि अनुग्रहः तेषां यवर्गस्थितं तेषां यवर्गे स्थितिर्भवति यकारात्मके पेयै यकारेण भवति रकारेण दहनम् और यकारेण यकारेण शोषणं शोषणं रकारेण दहनं वकारेण आप्लावनम् जी तेषां यवर्गस्थितं माया यवर्गे या माया स्थिता माया स्फूर्तिरहस्यमन्तरचिरात् उद्योतते स्वात्मनि अर्थात ये केवलं स्वप्नावस्थाया एव विवेकः यरलवानां द्वारेण न भवति किन्तु ये कृतधयाः यरलवानां त्रिनेत्रेषु अत्र त्रिनेत्रेषु नाम शम्भोः यदि शम्भोः त्रिनेत्र यद् स्वात्माभेदे नादेव देवमर्चयेत् इति नीत्या स्वयमपि त्रिनेत्रेषु चक्रन्यासः क्रियते तया रीत्या ये समुपासते तेषां यवर्गस्थितं यवर्गीया माया स्थिता मायाया स्फूर्तिः रहस्यं यद् वर्तते अन्तरचिरात् उद्योतते स्वात्मनि स्वात्मनि स मायाया रहस्यमयी स्फूर्तिः चिरात् अन्तरङ्गे अन्तःकरणे उद्योतते अन्तः अचिरात् उद्योतते माया स्फूर्ति रहस्यमन्तर नमस्कार सर नमस्कार चिरात् अन्तः विसर्गन्तः चिरात् यद् रहस्यमन्तरचिरात् यद्वा अचिरात् झटिति शीघ्रमेव उद्योतते स्वात्मनि शिवानन्देन मुनिना देशिकादेशवर्तिना तृतीयं मातृका चक्र विवेके व्याकृतं पदम् एक भवता कश्चित् त्वरा वर्तते नहीं सञ्चरणम् अच्छा पठ्यताम् इत्यन्तरेषदिह संकुचिते विमर्शे इत्यन्तरैषदिह संकुचिते विमर्शे संकोचमाश्रति बाह्यपदे प्रगाढम् संकोचमाश्रयति बाह्यपदे प्रगाढम् प्रत्येकमेव कलयन्त्यथभावमेवम् प्रत्येकमेव कलयन्त्यथभावमेवम् भूतानि पञ्चजगतो नियतः कलापः भूतानि पञ्चजगतो नियतः कलापः अथ स्कन्धान्तरमारभमाणः पूर्वोत्तरस्कन्धयोः सम्बन्धदर्शनाय पूर्वस्कन्धप्रमेयानुवादपूर्वकम् उत्तरस्कन्धप्रमेयं प्रस्तावति इह ईषत् संकुचिते विमर्शे ईषत् अन्तः संकुचिते विमर्शे बाह्यपदे प्रगाढं संकोचम् आश्रयति अन्तः संकुचित ईषत् संकुचिते विमर्शे नाम सुषुप्ति स्वप्न संकोचमाश्रयति बाह्यपदे जागृत अवस्थायां प्रत्येकमेव कलयन्त्यतिभावमेकं भूतानि पञ्चजगतो नियतः कलापः एवं प्रत्येकमेव एकैकाम् अवस्थाम् आदाय
संकोच और ईषत् संकुचित इत्यादि बाह्यपदे ईषत् ईषत् संकुचिते विमर्शे बाह्यपदे प्रगाढ़ं संकोचम् आश्रयति और द्वितीये प्रत्येकमेव कलयन् यथभावमेकम् एवं भूतानि पञ्चजगतो यतः कलापः पंचजगतः पंचभूतानि जगतः एवं विधः कलापः अर्थात् येषां सृष्टि इत्यादिकं नियतः भवति। अत्र अयमर्थो गम्यते भूतानां प्रत्येकं जी भूतानां प्रत्येकं पंचभूतात्मतया विलसनं स्वभावः सुषुप्ति स्वप्नयोरपि संकोच विषयत्वात् न उन्मिषति जागृति अतिसंकोच पदे तु समुन्मिषति एतेन भूतानामपि सर्वेषां सर्वभूतैः सह अविनाभाव संबंध नियम इति वेदितव्यम्। प्रत्येकं पंचभूतात्मतया विलसनं स्वभावः सुषुप्ति स्वप्नयोरपि संकोच विषयत्वात् न उन्मिषति जागृति अतिसंकोचपदे तु समुन्मिषति किं पंचभूतात्मतया विलसनम् एतेन भूतानामपि सर्वेषां सर्वभूतैः सह अविनाभावसम्बन्धः इति नियमः इति वेदितव्यम्। पंचभूतानां यत्किमपि तत् सर्वं पंचभूतात्मकम् इति नियमः अपि भवति। पाङ्क्तं ह वै इदं सर्वं पाङ्क्तेन सर्वम् इदं व्याप्तम् इति तैत्तिरीयश्रुतिः अपि पाङ्क्तं नाम पंचभूतात्मकं पंचात्मकं कथं सतीता जी पाङ्क्तं ह वै पाङ्क्तं वै इदं सर्वं जी पाङ्क्ति तत्र पङ्क्तिछन्दः अपि पंच पंच इति संख्या सम्बन्धेन भवति। अत्र आगमे एवं लिख्यते भूतानामपि सर्वेषां भूतैः सर्वभूतैः सह अविनाभाव संबंध नियम इति वेदितव्यम्। सर्वप्राणिजातानां पंचभूतात्मकम् इति एतावता ज्ञातव्यम्। इदानीं जागृत प्रस्तावे यद्वर्णपञ्चकमपूर्वकमादिवर्ग्यम् अन्तःस्थतां भजति संकुचिते तदीषत् तदीषत् तत्कादिवर्गतनुसंकुचितं नितान्तम् ऊष्मात्मकं च दधतेऽङ्कुरिताभिपूर्तिः यत् वर्णपञ्चकम् अपूर्वकम् आदिवर्ग्यं यत् पंचवर्णं वर्तते तत् अन्तःस्थतां भजति। अन्तःस्थः यरलवः जी अंतस्थः विरलवः अन्तःस्थतां भजति संकुचिते तदीषत् आदिवर्णानाम् आदिनाम् अकारादिवर्णानाम् कादिवर्णानाम् स्वर वर्ग संपदा आदि वर्ग स्वर वर्ग स्वर आदि वर्ग स्वर वर्ग अच्छा कार्यमन्ति अत्र कश्चित् वैषम्यं भवति वृत्ति और सूत्रे वैषम्यं भवति यद् वर्ण पंचकम् अपूर्वकम् आदि कादिवर्ग्य इति आदिवर्गे ईषत् संकुचिते
ईषत् संकोचे अंतस्ततां भजति। जी और ये यतोहि अर्थात ए आई ओ औ इत्येतेषां संकोचेन यरलव इति यकार वकार इति अंतस्तता भवति। आदिवर्गाणां स्वरवर्गाणाम् इदानीं जागृत प्रस्तावे कादिमान्तस्पर्शवर्णानाम् अचयतो अर्धमेव तत्कादिवर्गतनुसंकुचितं नितान्तं अनुसंकुचितं नितान्तं तत्कादिवर्गतनुसंकुचितं नितान्तं तत्कादिवर्गतनुसंकुचितं आदिवर्गतनुसंकुचितं नितान्तं नितान्तम् ऊष्मान्तकं च दधतेऽङ्कुरिता विभूति ऊष्मात्मकं च ददते अङ्कुरिता विभूतिः। ये संकोचादिकं प्रयत्नानि भवन्ति खलु। क्यों स्वामी पद? हाँ, संकोच प्रयत्न है, प्रयत्न है। संकोच इत्यादिकं हाँ, तदेव प्रयत्न है इत्यादि। इत्यादि हाँ हाँ, प्रयत्न इति इत्येनम् अधिकृत्य हाँ यकारादीनाम् अकारादिवर्णेभ्यः अन्तस्थानाम् उत्पत्तिः कथं भवति इति अस्मिन् सूत्रे स्थापितम्। कस्य अकारादि सम्बन्धः सुषुप्तिसम्बन्धः तकारादीनां जागृतसम्बन्धः अन्तस्थानां स्वप्नसम्बन्धः इति यथावत् द्वितीयस्कन्ध अनुसारेण ऊहनीयम्। जी टीका संकोचष्टवर्गः संकोचेन कथं भवति इति यवर्ण इत्यादि पठ्यतां रामसलाई जी। वर्गाणाम् आदित्वात् आदिवर्गः स्वरवर्गः तत्भवम् आदिवर्ग्यम् अपूर्वकम् अकारः पूर्वो यस्य वर्णपञ्चकस्य तद् अपूर्वकम् यद् वर्णपञ्चकम् अकारे अधिकार अकारे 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 इकार अकार इकार लिकार लिकार रूपम तदेवं वर्णपञ्चकम् ईषत् संकुचितं सत् ईषत् स्पष्टता प्रयत्न विषयतया ईषत् संकुचितं सत् अंतस्थतां यकारादि रूपतां भजति। इत्याकारस्य ईषत् संकोचो यकारः आकारस्य ईषत् संकोचो यकारः इकारस्य रेफः विकारस्य लकारः उकारस्य वकारः संकोचः मनसः एव लकारस्थानकस्य विसर्ग प्रमातृपर्याय देह रूपत्वाद् रूपत्वाद् आकार संकोचो नास्ति। मनसः एव लकारस्थानकस्य विसर्ग प्रमातृपर्याय देह रूपत्वात् आकार संकोचो नास्ति। एवं आकारादिवर्ण पंचकस्यैव रूपान्तरम् अंतस्थः वर्गः तदेव वर्ण पंचकम नितान्तं संकुचितं स्पष्टता विषयतया संकुचितं सत् कादिवर्गतनु कवर्गादि वर्ग पंचकस्य रूपम् अकारस्य संकोचः कवर्गः इकारस्य संकोचः चवर्गः विकारस्य संकोचश्चवर्गः लकारित्यस्य संकोचस्तवर्गः उकारस्य संकोचः प्रवर्गः अथ तदेव वर्णपञ्चकम् अंकुरिताभिपूर्ति ईषद्वृत्ति प्रयत्न विषयतया अंकुरित पूर्णत्वं तद उष्मात्मकं च तदते भजति। पवर्ग पंचकस्य रूपेण संकुचितस्य आकारादिवर्ण पंचकस्य ईषत् पूर्णत्व रूपा उष्माणा इत्यर्थः। चवर्गस्य ईषत् पूर्णत्वं शकारः तवर्गस्य ईषत् पूर्णत्वं सकारः तवर्गस्य ईषत् पूर्णत्वं सकारः कवर्गस्य ईषत् पूर्णत्वं हकारः एवं कारण रूपस्याकारादिवर्ण पंचकस्यैव
दश विशेषास् तत्कार्य रूपाः सर्वे वर्णाः इति विवेकः। श्रवणम्। अस्मिन् श्लोके जी प्रयत्नभेदेन जी जाग्रदवस्थायाः जागृतस्थानीय पराणाम् अन्यत्र अवस्थासु अन्तस्थो उष्माणादिषु कर्षादिषु कथं समन्वयः भवति इति एतावता प्रोक्तं। न सुषुप्ति अवस्था जी जागृत अवस्थायां इदमस्य प्रकरणस्य जागृत स्कंद इति चतुर्थः। जागृत अन्य अग्रिमः पठ्यतां सतीशा जी। जी अग्रिमं श्लोकम् श्लोकं पठ्यताम्। स्थानेन साधितधरा प्रभृति स्वभावे स्थानेन साधितधरा प्रभृति स्वभावे वर्णोत्करे भवति मातृपदं पवर्गः वर्णोत्करे भवति मातृपदं पवर्गः आत्मा मनस्तदनु वृद्धिरहंक्रिया च बुद्धिरहंक्रिया च आत्मा मनस्तदनुबुद्धिरहंक्रिया च प्राक्चेतसः प्रकृतिरप्यवरं अवरोहभङ्ग्या प्राक्चेतसः प्रकृतिरप्यवरोहभङ्ग्या तो टीकां पठ्यताम्। अस्य सरलः अन्वयः क्रियते जी श्लोकस्य। न भवति किम्? क्लिष्टमस्ति। न भवति। ध्वनि न आयाति किम्? आयाति आयाति क्लिष्टम्। आयाति ध्वनि आयाति। मम ध्वनिः आगता? हाँ जी स्वामिनाथ आयाति आयाति। स्थानेन साधितधरा प्रभृति स्वभाव प्रकृति पृथिवी अप तेजो वायु आकाश इति इदानीं स्वभावः। जी सतीशा जी जी गतसूत्रे प्रयत्नमुखेन एतेषां वर्णानां स्वराणां जी संगतिः इदानीं स्थानमुखेन एतेषां संगतिः भवति। पंचम चतुर्थ खंड पंचमः वा? चतुर्थ खंड चतुर्थः खण्डः श्लोक संख्या द्वितीयं तृतीय श्लोक। एतावता ऊष्मात्मकं च ददते पूरितापि पूर्तिः। द्वितीये श्लोके इदानीं तृतीयः पठ्यते। तृतीयः जी तत्कार्यव स्थानेन साधितधरा प्रवृत्तिस्वभावे वर्णोत्करे भवति मातृपदं पवर्गः। एतावता प्रयत्नेन साधितम्।
इदानीं स्थानेन धरा प्रवृत्ति स्वभावे धरा न पृथ्वी प्रवृत्ति स्वभावे वर्णोत्करे भवति मातृपदं पवर्गः मातृपदं जागृतावस्थायां पवर्गः भवति पभ बभ म इति पवर्गस्य धरा प्रवृत्ति पृथिव्यां तेजो वायु आकाश इति वाचकाः भवन्ति। आत्मा मनस्तदनुभूतिरहं क्रिया च प्राक्चेतसः प्रकृतिरप्यवरोह भंग्या इति पवर्गेण पृथिव्यादि पंचमहाभूतानि भवन्ति ककारम् आरभ्य मकारपर्यन्तं यदि ककारः भवति किं पृथ्वी ककारः भवति कवर्गः पवर्गे पृथिव्यादि पंचमहाभूतानां मातृवर्गे जागृतावस्थायां आत्मा मनस्तदनुभूतिरहं क्रिया च प्राक्चेतसा प्रकृतिरप्यवरोहभंग्या पकारे तद्भावकत्वे तत्स्वरूपत्वम् उपचारतः मकार आत्मा आत्मना पुरुषतत्त्वः भकारेण मनः आत्मा इति पदेन पुरुषः अत्र विप्रेतम् वकारो बुद्धिकृतं पकारो अहंकारः पकारः प्रकृतितत्त्वम् इति विज्ञेयम् आरोहपदे यदि मकारं ककारपर्यन्तं मन्यते तर्हि पकारे भवति यदि कारम् आरभ्य मकारपर्यन्तं गम्यते तर्हि मकारः भवति पुरुषः मकारः भवति मनः वकारः भवति बुद्धितत्त्वं पकारः भवति अहङ्कारः। स्पष्टं? जागृतावस्थायाः विवेकः चलति मातृकाक्षरानुसारी मातृकानि च मातृकाश्चात्र स्वराः स्पर्शाः सन्ति स्पर्शेषु मातृवर्गे पकारस्य पृथ्वी आकाशे पंचमहाभूतानां पवर्ग इति सम्बन्धः पवर्गेण अन्वयः पवर्गेण आरोहक्रमेण पवर्गेण सम्बन्धः अवरोहक्रमेण आत्मा अर्थात् पुरुष प्रकृति मनोबुद्धि चित्त अहंकारः मनोबुद्धि अहंकारः। स्पष्टं? मनोबुद्धि अहंकार प्राक् चेतसः प्रकृतिरप्यवरोहः चेतसः प्राक् प्रकृतिरपि चित्तः प्रकृति एकैव भवति तत्र अन्तःकरणत्रयं भवति। स्पष्टं न वा? न स्पष्टं? केवलं कल्प्यते खलु विचारणा अथवा एवं भवति इत्यत्र काचित् युक्तिर्भवति केवलं कल्पना क्रियते युक्तिः कल्पना क्रियते यथा अद्य कः दिनतत्त्वं किं वर्तते दिनतत्त्वं भवति दिनतत्त्वं वदामि दिनतत्त्वं भवति अद्य 15 दिनाङ्क घ्राणदिनतत्त्वं भवति घ्राणतत्त्वं तत्र नम् इति भवति घ्राण एवं पवर्गे वाक्पाणि पादपायु उपस्थः भवन्ति तत्त्वदृष्ट्या तु पवर्गे पाणि वाक्पाणि पादपायु उपस्थः इति पवर्गे किन्तु अत्र जागृतावस्था संबंधी स्पर्शाणां
कार्यारभ्य मकारं विपरीतं मन्यते क्रमेण आरोह आरोह एवं एवं अस्य विचारः क्रियताम् आरोह भंगे स्थानेन साधितधरा प्रवृत्ति स्वभावे वर्णोत्करे भवति मातृपदं ये पकारस्थानीयाः पृथिवी पकारस्थानीयाः वायुः आपः बकारस्थानीयः तेजः भकारस्थानीयः जलम् मकारस्थानीयः वायुः आकाशश्च पवर्गस्य अत्र अस्माकं क्रमे पवर्गः भवति मनोबुद्धि चित्त अहंकार इत्येव पवर्गः अवरोहक्रमे भवन्ति अवरोहक्रमे अवरोहया भवन्ति पंचमहाभूतानि आत्मा मनः बुद्धि अहंकार क्रिया अवरोहभंग्या भवन्ति मनोबुद्धि अहंकार इदानीं स्पष्टम् जी अत्र द्वेधा ऊहा भवति आरोहभंग्या वर्गः अवर्गस्य पृथिव्यादिकम् और आरोह स्थाने भवन्ति आरोहभंग्या किं भवति आत्मा मनः बुद्धि अहंकार प्रकृति मतांतरे आत्मा प्रकृति भवितव्यः किन्तु अर्थक्रमः बलियान् भवति अतएव आत्मा मनस्तदनुबुद्धिरहंक्रिया च प्राक्चेतसः प्रकृतिरप्यः अवरोहः भंग्यः पवर्गः एतावता मीमांस्यते स्थानभेदेन इदानीं स्थानभेदेन पकारादिवर्णानां कथं समन्वयः भवति इत्येव मीमांस्यते अस्य अन्वयः जातम् जातम् एतावता प्रयत्नेन साधिते यद्भवति तत्प्रथमे द्वितीये सूत्रे प्रोक्तं प्रयत्नेन तृतीये सूत्रे स्थानेन कथं साध्यते इति प्रोक्तं धरा प्रवृत्ति स्वभावे वर्णोत्करे मातृपदं पवर्गः भवति धरा पृथ्वी वायु तेज आकाश इत्यादिषु पभम इति पवर्गः भवति अवरोहभंग्या पवर्गे भवन्ति मनोबुद्धिचित्त अहंक्रिया आत्मा प्रकृतिश्च आत्मपुरुषः प्रकृतिश्च इदानीम् अस्य विस्तरः पठ्यताम् जी सतीश जी स्थाने इत्यनेन अथ कदम्बकस्य स्थानवशात् रूपत्वविवेकं प्रागुक्तप्रमेयतया सूचयन् इति तत् प्रमातृपदस्य पवर्गस्य वर्णपञ्चके तत् प्रतिपाद्यं तत्त्वपञ्चकम् उत्पादयति स्थानेन कण्ठताल्वादिना साधितधरा प्रभृतिस्वभावे प्रागुक्तप्रक्रियया नीच उच्चस्थाने पर्यालोचनया निश्चितपृथिव्यादिस्वभावे वर्णोत्करे स्पर्शवर्णकदम्बे पवर्गः मातृपदं प्रमातृस्थानं भवति। यद्यपि कवर्गस्यैव व्यापकतया प्रमातृपदत्वं तथापि चैत्यस्य प्रमातृत्वं वैकारिकं चितः प्रमेयत्वं च
इति तथेति चित्पदस्य पवर्गस्य प्रमातृपदव्यवहारः पूर्वशासनया इति निरवर्त्यते। अवरोहभङ्ग्या विलोमक्रमेण मकारम् आरभ्य एकार पकारपर्यन्तम् इत्यर्थः। आत्मा मनः बुद्धिः अहङ्क्रिया प्रकृतिः इति पवर्गवर्णानां विलोमक्रमेण तत्त्वपञ्चकस्वरूपता तद्भावकत्वे तत्त्वत्वम् उपचारतः मकारः आत्मा पुरुषतत्त्वम् इत्यर्थः। हकारः मनस्तत्त्वं, वकारः बुद्धितत्त्वं, हकारः अहङ्कारतत्त्वं, पकारः प्रकृतितत्त्वम् इति विज्ञेयः। पकारादिवर्णपञ्चकस्य पृथिव्यादि आकाश अन्तरतायां सत्यामेव प्रकृत्यादि व्यवहारः। पृथिवी अंशः प्रकृतिः, जलोंशः अहङ्कारः, अग्निंशः बुद्धिः, वायुवंशः मनः, आकाशांशः पुरुषः इति विवेकः। एवम् इतरवर्गचतुष्टयस्यापि प्रथमवर्णादारभ्य पृथिव्यादिंशतत्वे सत्येव वक्ष्यमाण तत्तत्तत्त्वरूपता। ननु पुरुषतत्त्वानन्तरं प्रकृतितत्त्वमिति प्रवादः तत् कथमत्र क्रमविरोधः इत्यत्राह प्राक्चेतसः इति। चेतसः मनसः प्राक् प्रकृतिरिति तत्त्वोदयक्रमः अकार पृथिवीरूपयोः पुरुषप्रकृत्योः धर्मिणोः अनन्तरं तद्धर्मभूतानां मनोबुद्ध्यहङ्काराणाम् उदयस्य उपपत्तिः। तथापि तेषामेव धर्माणां धर्मिद्वयमध्ये एव मध्यगता परिगणना। उदयापेक्षया धर्माणां धर्मिद्वयानन्तर्यम् अनवस्थित्यपेक्षया तु धर्मिद्वयमध्यत्वमिति भावः। मध्यत्वेपि मनसः पुरुषधर्मत्वात् तत्समीपे एव अवस्थानम्। अहङ्कारस्य प्रकृतिधर्मतया प्रकृतिसमीपे एव स्थितिः। मनः मनोहङ्कारयोर्मध्ये उभयधर्मस्य बुद्धेः स्थितिः इति विज्ञेयम्। विसर्गव्याप्तो प्रकृत्यहङ्कारबुद्धिमनः पुरुषाः इति बिन्दुव्याप्तो पुरुषमनोबुद्ध्यहङ्कारप्रकृतयः इति क्रमः। तदत्र विसर्गव्याप्तेः प्राथम्यात् प्रकृत्यादिकः क्रमः अङ्गीकर्तव्यः। तस्य आरोह अवरोह क्रमश्च विसर्ग बिंदु इति व्याप्ति अनुरोधेनैव भवति। स्वामिचरण मया अनुमतिं प्राप्यते। किञ्चित् कार्यं समयः 5:45 प्रणम्य। अच्छा अधिकम् एव। अच्छा नारायण। इदानीं के सन्ति? रामसलाही जी। जी स्वामीपाद जी। नमस्ते स्वामीपाद। अच्छा ध्वनि आयाति स्वामीपाद? किञ्चित् आमाम् आयाति। किञ्चित् अग्रे सरामः। जी स्वामीपाद। एतावता मनोचित्त अहङ्कार इत्यादीनां क्रमः अस्माभिः अधिगतम्। श्रोत्रादिकं खलु तवर्गमयं विलोमात्। श्रोत्रादिकं खलु तवर्गमयं विलोमात्। वागादिपञ्चकमिदं चटवर्गरूपम्। वागादिपञ्चकमिदं चटवर्गरूपम्। शब्दादिखाद्यपि च वर्गकवर्गरूपम्। शब्दादिखाद्यपि च वर्गकवर्गरूपम्। एतानि वायुदहनाम्बुमही विलासाः। एतानि वायुदहनाम्बुमही विलासाः। पवर्गस्य एतावता प्रतिपादनं कृतं प्रथमे सूत्रे। इदानीं तवर्गस्य प्रतिपादनं क्रियते। श्रोत्रादिकं खलु तवर्गमयं। तवर्गस्य तथा दध न इति श्रोतृत्वचक्षुजिह्वारसना घ्राणानां पर्यायः। तवर्गमयं विलोपात् वागादिपञ्चकमिदं चटवर्गरूपम्। वागादिपञ्चकं यदि विलोमात् विलोमेन विसर्गव्याप्त्या पुरा प्रोक्तं विसर्गव्याप्त्या भवति आरोह, बिन्दुव्याप्त्या भवति अवरोह। यदि इदानीं बिन्दुव्याप्त्या विलोमक्रमेण क्रियते
तो श्रोत्रादिकं किं भवन्ति तवर्गे वागादिकं भवति। तवर्गे वाक् पाणिपाद उपस्थपायुः इति तवर्गस्य मातृकापि तवर्गस्य सम्बन्धः भवति। तवर्गरूपं शब्दादिः टवर्गः शब्दस्पर्शरूपरसगन्धः खाद्यपि चवर्ग कवर्गरूपम् एतानि वायुदहनाम्बु मही विलासा। एतानि पृथ्वी अप तेज वायु आकाश इत्यादि ये विलोम क्रमेण और अनुलोम क्रमेण स्पर्शाणां पृथिव्यादि और मकार पृथ्वी पर्यन्तं पुरुषादि पृथ्वी पर्यन्तं पुरुषादि और पृथिव्यादि पुरुष पर्यन्तानां व्यवस्था कथं भवति इति अनेन मन्त्रेण सूचितम् अस्ति। स्पष्टम्? जी। अस्य टीकां पठ्यताम्। पवर्गवर्णप्रतिपाद्यानि पवर्गवर्णप्रतिपाद्यानि तत्त्वानि उक्त्वा तवर्गादिवर्णप्रतिपाद्यान्यपि तत्त्वानि व्युत्पादयति। श्रोत्रादिकम् इत्यादि। श्रोत्रादिकं श्रोत्र त्वक् चक्षुर्जिह्वा घ्राणरूपं तत्त्वपञ्चकम्। विलोमात् तवर्गमयम् विलोम क्रमिक तवर्ग रूप नकारादित तवर्गान्तवर्ण पंचक रूपमित्यर्थः। अत्रापि नकार प्रतिपाद्यं श्रोततत्त्वम् आकाशांशः, धकार प्रतिपाद्या त्वक् वायुवंशः, धकार प्रतिपाद्यं चक्षुस्तेजः तेजोवंशः, थकार प्रतिपाद्या जिह्वा जलांशः, तकार प्रतिपाद्यः प्राणः पृथिव्यंशः इति विज्ञेयम्। इदं प्रत्यक्ष निर्देश्यं भागादिपञ्चकञ्च वाक्पादपाणुपस्थपायु रूप तत्त्वपञ्चकम्। विलोमादित्यस्यापि अत्रापि सम्बन्धः। विलोम क्रमिक प्रवर्ग रूपं नकारः आकाशांशो भाग, ढकारः वायुवंशः पादौ, डकारस्तेजोवंशः पाणि, ठकारो जलांशः उपस्थः, टकारः पृथिव्यंशः वायुः, शब्दादि शब्द स्पर्श शब्दादि पायु शब्दादि शब्द स्पर्श रूप रस गंध रूप तत्त्वपञ्चकमाकाशाद्यपि च आकाश वायु अग्नि जल पृथ्वी रूपं तत्त्वपञ्चकं च क्रमेण चवर्ग कवर्ग रूपम्। अत्रापि विलोमाद् इत्यस्यानुवृत्तिः। यकारः आकाशांशः, झकारो वायुवंशः स्पर्शः, जकारस्तेजो अंशो रूपं, छकारः सलिलांशो रसः, चकारः पृथ्व्यंशो गन्धः, अंगकारः आकाशः, गकारो वायुः, गकारस्तेजः, खकारः सलिलं, ककारः पृथिवीति विवेकः। एतानि तवर्गादि वर्ग चतुष्टय तत्त्वानि वायुदहनाम्बुमही विलासाः। वायोस्तवर्गाधिष्ठात्वात् तवर्ग प्रतिपादितत्वानि वायुविलासा इति ज्ञेयम्। अग्नेष्टवर्गाधिष्ठात्वात् तवर्ग प्रतिपादितत्वानि अग्निविलासाः। जलस्य चवर्गाधिष्ठात्वात् चवर्ग प्रतिपादितत्वानि जलस्य विलासाः। पृथिव्याः कवर्गाधिष्ठात्वात् कवर्ग प्रतिपादितत्वानि पृथ्वी विलासा इति विवेकः। देहात्मिका प्रकृतिरान्तररूपमुर्व्याः देहात्मिका प्रकृतिरान्तररूपमूर्भ्यः सूक्ष्मं जलस्य खलु रूपमहं क्रिया स्यात्। सूक्ष्मं जलस्य खलु रूपमहं क्रिया स्यात्। अग्नेस्तु बुद्धिनिलयस्य मनोऽन्तरात्मा
अग्नेस्तु अग्नेस्तु बुद्धिरनिलस्य मनोन्तरात्मा मनोरन्तरात्मा प्रकृतिजः क्षितिसर्गबीजम् सर्गः खलु खलु सर्गः खलु प्रकृतिजः चितिसर्गबीजम्। क्षितिसर्गबीजम्। एकैकं वर्णशः एतेषां तत्त्वानां समन्वयं कृते सति इदानीं वर्गशः कवर्ग चवर्ग टवर्ग इत्यादीनां पृथिव्यादिभ्यः सम्बन्धः क्रियते। देहात्मिका प्रकृतिरान्तररूपम् उर्व्या सूक्ष्मम् अन्तः प्रकृतिः देहात्मिका पृथ्वी भवति। जलस्य सूक्ष्मं रूपम् अहङ्कारः भवति। अग्नेः निलयः बुद्धिः अग्न्यात्मिका भवति। मनः अन्तरात्मा सर्गः प्रकृतिः भवति। प्रकृतिजः क्षितिसर्गबीजम्। इदानीं मनबुद्धि अहंकार प्रकृति और पुरुष इत्येतेषां पंचमहाभूतानां एकैकं वर्गशः कृत्वा मनबुद्धि चित्त अहंकार इत्यादीनां समन्वयः क्रियते। चवर्गस्य ये पठितं भवता अस्य वर्गादिचतुष्टयतत्त्वानि एतानि तवर्गादिचतुष्टयतत्त्वानि वायुदहनाम्बुमही विलासाः वायोस्तवर्गाधिष्ठातृत्वात् तवर्गप्रतिपाद्यानि पञ्चमहाभूतेषु एकैकं वर्गशः कृत्वा समन्वयः कृतम्। तदनन्तरं स्थूलस्य पृथिव्यण्डस्य वर्गवर्णरूपं प्रकृत्यन्तं रूप सूक्ष्मरूपतया कारणम् इति प्रतिपादयति। देहात्मिका अग्रे पठ्यताम्। देहात्मिका देह रूपिणी प्रकृतिः देहाभिमान एव प्रकृतिरिति व्यवह्रियते। सा प्रकृतिः ऊर्व्याः पृथिव्याः कवर्गरूपिण्या इति भावः। आन्तरम् अन्तः कक्षा स्थितं रूपं स्वरूपं सूक्ष्मं रूपम् अहंक्रिया अहंकारः स्यात् खलु। अग्नेष्टवर्गरूपस्य अंतरात्मना बुद्धिः अनिलस्य तवर्गरूपस्य अंतरात्मना मनः एवं प्रकृतिजः सर्गः संसारः पवर्गवर्णचतुष्टयं भवति। रूप प्रकृति संसारः क्षितिवर्गस्य कवर्गादिवर्गचतुष्टयात्मनः पृथिवी संसारस्य बीजं कारणं सूक्ष्मस्य प्रकृति संसारस्यैव स्थूलभावः पृथिवी संसारः इति। प्रकृति संसारस्य ब्रह्मांड पर्यायस्य प्रकृत्यन्तस्य प्रकृत्यन्तन्तु माया विलासः तात्पर्यम्। प्रकृत्यन्तस्य पृथिव्यन्त मूलतत्त्वम् प्रकृत्यन्तस्तु माया विलासः तात्पर्यम्। अतएव चतुरस्य रूपस्य प्रकृत्यन्तस्य रविबिम्बत्वं दशार युग्म रूपस्य पृथिव्यन्तस्य रश्मिचक्रत्वं विभाव्यते महायन्त्रे विभाव्यते। जी। तो अस्य प्रयोजनं श्रीचक्रे अस्य समन्वयः कथं भवति? चतुरस्य रूपस्य प्रकृत्यन्तस्य रविबिम्बत्वं नाम भूपुरम् आरभ्य अष्टदलपर्यन्तं दशारयुग्म चतुरस्रस्य दशारयुग्मरूपं रूपस्य पृथिव्यन्तस्य रश्मिचक्रत्वं महायन्त्रे विभाव्यते। अच्छा, दशारिति सम्पदः चतुर्थः क्रमः यत् तत्र नाभिपर्यन्तं मणिपूरकचक्रं यावत् तस्य रविबिम्बत्वं
अच्छा। अतएव चक्रस्य रूपस्य दसार युग्म रूपस्य प्रतिभ्य दसार युग्म इति कृत्वा अ, दशारे रविबिंद जी सूर्यचक्रं भाव्यते। जी जी पृथिव्यन्तस्य रश्मिचक्रत्वं महायन्त्रे भाव्यते। तत्र पुरा यत् जी। प्रोक्तं दशारयुग्मे हम्म। रविबिम्बत्वं प्रथमे खण्डे यत् प्रोक्तं तत् पुनः इदानीं किञ्चित् विस्मृतिपथं प्रयातः। पुनः तत्र जी अवलोकनीयम्। रविबिम्बत्वं दशारयुग्मरूपस्य पृथिव्यन्तस्य रश्मिचक्रत्वं महायन्त्रे भाव्यते। श्रीचक्रे दशारे हम्म। दशा पृथिव्यन्तस्य रश्मिचक्रत्वं महायन्त्रे भाव्यते। दशारयुग्मरूपे सूर्यचक्रम्। ये साधारणतया तु अत्र चतुर्दशारद्वयम् आदाय रवि सूर्यचक्रं भवति। किन्तु अत्र प्रमात्र जड प्रमात्र रूपं चतुर्दशार्चक्रस्य सर्वाधिवर्ष्यत्वात् दशारयुग्मे चतुरस्र इति चतुर्दशस्र तावत् श्रेष्ठतरं प्रतिभाति। जी। देहात्मनो प्रकृतिपूरुषयोः प्रमाता देहात्मनो देहात्मनो प्रकृतिपूरुषयो प्रकृतिपुरुषयोः प्रमाता प्रमाता देहोऽत्र तस्य निलयो वितङ्गमात्मा देहोऽत्र तस्य निलयो तदङ्गमात्मा विततङ्गमात्मा यथा भवति मातृपदं वपुश्चेत् आत्मा आत्मा यथा यथा भवति भवति मातृपदं मातृपदं वपुष्येत् वपुश्चेत् तल्लीनमस्त्यविरहः शिवयोः स्वभावः। तल्लीनमस्य तल्लीनमस्य विरहः विरहः शिवयोः शिवयोः स्वभावः। स्वभावः। देहात्मनो प्रकृतिपूरुषयोः प्रमाता देहोऽत्र तस्य निलयोऽपि तदङ्गमात्मा आत्मा यथा भवति मातृपदं वपुश्चेत् तल्लीनमस्य अस्ति अविरः शिवयोः स्वभावः। शिवयोः अविरहः अविनाभावः अपार्थक्यं तस्य स्वभावः भवति आत्मनः। आत्मा यथा भवति मातृपदं यदि मातृ शरीर देहोत्र तस्य देहात्मनो प्रकृतिपूरुषयोः प्रमाता देहस्य प्रकृतिपुरुषयोः प्रमाता देहः अत्र तस्य निलयोऽपि तदङ्गमात् तस्य देहस्य लयः तस्य आधारभूतम् अपि तदङ्गम् आत्मा भवति। आत्मा यथा मातृपदं वपुः यथा देहश्चेत् आत्मा यदा मातृपदं भवति तल्लीनमस्त्य विरह तस्य मातृपदम् अपि तत्रापि यः लीनं भवति तस्य लीनम् अविरः शिवयोः अविनाभावस्वभावः तस्मिन् तस्य यस्मिन् दशायां मातृदशायाः लये सति तदानीं शिवयोः ईदृशः स्वभावः अविनाभावस्वभावः भवति। शिवस्य शक्तिश्च शिवयोः स्वभावः एवं विधा भवति। देहात्मनो देहात्मपर्याययोः प्रकृतिपूरुषयोर्मध्ये प्रकृतिदेह पुरुषः आत्मा अनयोर्मध्ये अत्र विसर्गप्रकरणे देहप्रमाता तस्य देहस्य निलयः आश्रयोऽपि आश्रयः अपि विमर्शतत्वपरिणामरूपस्य आत्मनः प्रकाशं विना न कुत्रापि उपपद्यते। धर्मस्य धर्मिणि एव आश्रयणम् इति नियमात्। देहस्य आश्रयः अपि तस्य निलयोऽपि आश्रयोऽपि शब्दे अङ्गित्वसंभावना प्रकृति लिङ्गाङ्गित्वं भावः आत्मनः प्रकाशं विना न कुत्रापि उपपद्यते। धर्मस्य धर्मिण्येव आश्रयणम् इति नियमात्। आत्मा तदङ्गं तस्य देहस्य अङ्गं तदन्तर्गतत्वेन तदङ्गत्। आत्मा अत्र देहात्मनो देह इति प्रकृतिः आत्मानां पर्यायः
आत्मानं पुरुषः इति सर्वत्र अस्य सर्वत्र अन्वयः अध्याहर्तव्यम्। सर्गप्रमातृदेहस्य प्रकृतिपर्यायस्य व्याप्तौ आत्मा तदन्तर्गतः सन् तदङ्गतां भजते। यथा आत्मा प्रमातृपदं प्रमातृस्थानं भजति आरोहते च तत्र बिन्दु व्याप्तिपदे तल्लीनं तस्मिन्नात्मनिलीनं एकरसीभूतं वपुः अस्ति सत्ताम् अवलम्बते न तो परमोच्छेदः प्राप्नोति। तथात्वे विमर्शपदस्य अपुनरुदय प्रसंगात् विमर्शस्य पुनः पुनरुदय प्रकाश व्याप्तौ अपि विमर्शस्य आत्यन्तिकोच्छेदो न संभाव्यते इत्यवधारणीयम्। प्रकाश विमर्शयोर इतरेतर व्याप्तौ उभयोर अप्यनुच्छेदं प्रतिपादयति अविरः। न तो प्रकाशस्य उच्छेदः भवति न तो विमर्शस्य उच्छेदः भवति तर्ह्येव न भवति यतो हि प्रकाश विमर्शयोर इतरेतर व्याप्तिः। यद्वा व्याप्य अन्योन्य व्याप्य व्यापक भाव प्रकाशः व्याप्यः विमर्शः व्याप्नोति विमर्शः व्याप्यः प्रकाशः व्याप्नोति तर्ह्येव तेनैव कारणेन उभयोर अविरः। इमे अविरः नाम रहयितुं न शक्यन्ते। प्रकाशः विमर्शः प्रकाशात् रहयितुं न शक्यते। न शिवश्च शिवाच शिवश्च तयोः शिवयोः अविरः अन्योन्या विना भावः स्वभावः नैसर्गिक इत्यर्थः। निसर्गतः एव शिवयोर अविनाभावः। प्रकाशं विना विमर्शो न विमर्शं विना प्रकाशोऽपि न किन्तु प्रकाशव्याप्तो विमर्शस्य प्रकाशैकरस्येन स्थितिः विमर्शव्याप्तो प्रकाशस्य भिन्नरसत्वेनैव स्थितिरिति विभागः। अत्र मूले यत्र देहे देह इति पदं वर्तते तत्र देहात्मनो प्रकृतिपुरुषयोः एवम् अन्वयः। देह आत्मा पुरुषः। देहात्मा इति शरीरं त्वं शम्भो शशिमिहिरवक्षुरुहयुगम्। भगवत्याः स्तवने एवं प्रोक्तं यत् त्वं शम्भोः शरीरं शम्भोः पुरुषस्य शरीरं देह अत्र देहात्मनोः प्रकृतिपुरुषयोः अविनाभावः भवति। प्रकाशविमर्शयोः रहयितुम् अतैव शिवयोः अविनाभावः भवति। समय जातः समय समाप्तम् अग्रे वा जाता इदानीम् इदं पूर्णं कृत्वा विरमामः। प्रकाश भिन्न रसत्वेनैव स्थितिरिति भावः। प्रकाशस्य भिन्न रसत्वेनैव स्थितिः इति विभागः। जाड्यादहं कृतिरिव प्रतते विमर्शो बुद्धिर्जडतया मनसस्त्वजाड्यात् जाड्यादहङ्कृतिरिति तथे विमर्शो बुद्धि जडा जडतया। दिवाकर जी इदानीं विरमामः, बहु समय आ जाता। त्रयं स्यात् सौषुप्त जागृतवशेष दशा निदानम्। अस्य विचारः श्वः भविष्यति। ओम पंचाशद्वर्णभेदैर्विहितवदनो पादिकुच्चबच्चो देहां भासुत्कपर्देशां भासुत्कपर्दा कलितशकलाम् इन्दुकुन्दावदाताम् अच्छस्य कुम्भचिन्ता लिखितबरकरां तीक्ष्णाम् अप्यसंस्थाम् अच्छा कल्पाम् आरतीं तां नमामि। यः स्फाटिकाक्षगुणपुस्तककुण्डिकाढ्यां व्याख्यासमुद्यतकरां शरदेन्दुषुप्तां पदमासनां च भवतीं हृदये उपास्ते मातः सैव कविच तार्किकचक्रवर्ती।
उद्धान काम परमार्थ सर्वज चंड चंड द्युति द्युतिमुपासित षट् प्रकारां मोह विपेन्द्र कदनोद्यत बोध सिंह लीला गुहां भगवतीं त्रिपुरां नमामि। नारायण। स्वामी पादा पुरुष प्रणम्यन्ते पुराण प्रणम्यन्ते स्वामी। प्रणमते स्वामी। एकादशी श्वः वर्तते परश्वः वा? स्वः स्वामी स्वः वर्तते स्वामी पादा स्वः। अच्छा नारायण। एकैकं यदि वा पृथक् क्रमगतं यद्वा स्थितं तत्क्रमात्